नमो नमः। अस्मिन् संसारे ये जनाः निवसन्ति, याः स्त्रियः निवसन्ति, सर्वेषु एव कदाचित् आलस्यगुणः दृश्यते। आलस्यः नकारात्मकः गुणः अस्ति, यः एव शत्रुरूपः सर्वान् सर्वाश्च नाशयति। आलस्यगुणः आलस्यः नाशयति। आम कार्यं करिष्यामि, पश्चात् करिष्यामि, अधुना न करिष्यामि। एवं ये या वा आलस्येन प्रभाविता भवति, सा वा कार्यं न करोति। करिष्यामि इति लिट् लकारे तस्याः च समयः व्यतीतो भवति। अतः आलस्यः दुर्गुणः वर्तते, मनुष्यस्य शत्रुरूपः वर्तते। आलस्यः न कर्तव्यः इति वचनं बहुभिः ज्ञानिभिः गुणिभिः ऋषिभिः एव कथितमस्ति। अस्तु, एषः दुर्गुणः अस्माभिः त्यक्तव्यः। नमो नमः।